सुरभारती समुपासकाः, संस्कृतानुरागिणः, प्रियाः श्रोतारः, नमस्कारः। संस्कृत साप्ताहिकीति कार्यक्रमे भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। अहमस्मि पुनीत त्रिपाठी, कार्यक्रमस्यास्य उद्घोषकः। उपस्थितोऽस्मि नूतनम् अङ्कम् आदाय। आगच्छन्तु सर्वप्रथमं शृण्मः निधिना प्रस्तुतम् अद्यतनं कुम्भसम्बद्धाः वार्ताः। अखाड़ा समूहाः सन्तानां साधूनां च संघटितस्वरूपाः सन्ति, ये सनातनधर्मस्य रक्षणं कुर्वन्ति, आध्यात्मिकपरम्पराः च धारयन्ति। महाकुम्भे तेषां विशिष्टं महत्त्वं वर्तते, यतोहि अयं हि निश्चप्रचं सन्तानां ऋषीणां च परस्परसंग्रहणस्य, धर्मस्य प्रचारस्य च मञ्चो विद्यते। धर्मस्य संस्कृतेः च रक्षणार्थम् अखाड़ा समूहानां स्थापना जाता। प्राचीनकाले धर्मरक्षार्थं शस्त्राणाम् उपयोगे अपि एते प्रशिक्षिताः आसन्। अखाड़ा समूहाः गुरुशिष्य परम्परायाम् आधारिताः सन्ति। प्रत्येकस्मिन् अखाड़ा समूहे एकः गुरुः भवति, यस्य नेतृत्वे शिष्याः तपः, साधना, योगं च कुर्वन्ति। अखाड़ा समूहेषु संलग्नाः साधु सन्ताः च लौकिक जीवनं त्यज्य आध्यात्मिकाभ्यासे निमग्नाः भवन्ति। ते तपस्विनः, योगिनः च वर्तन्ते। महाकुम्भस्य समये अखाड़ा समूहानां सन्तानां समागमं न केवलं धार्मिक कार्यक्रमः, अपितु धर्मस्य संस्कृतेः च विषये जागरूकतायाः प्रतीकमपि वर्तते। अखाड़ा समूहानां शोभायात्राभिः महाकुम्भे धर्मस्य, आध्यात्मिक शक्तेः च प्रदर्शनं भवति। अत्र नागा साधूनां, वैरागिणां, अन्यानां साधूनां च संगमः भवति। महाकुम्भस्य समये अखाड़ा समूहानां गुरुः, सन्ताः च धर्मस्य, योगस्य, आध्यात्मिकतायाः च विषये प्रवचनानि, उपदेशाः च ददति। एतद् धर्म प्रति तेषां निष्ठां दर्शयति। अस्मिन् वर्षे महाकुम्भे 13 प्रमुखाः अखाड़ा समूहाः उपस्थिताः वर्तन्ते, ये मुख्यतया 3 भागेषु विभक्ताः सन्ति। एतेषु 3 प्रकारेषु अखाड़ा समूहेषु 13 भिन्नाः समूहाः अपि विद्यन्ते। एतेषु समूहेषु जूनाखाड़ा, निरञ्जनी अखाड़ा, महानिर्वाणी अखाड़ा, अटल अखाड़ा समूहाः च वर्तन्ते। धन्यवादाः। अयि सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकवृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। अमेरिका, फ्रांस, जर्मनी, ब्रिटेन, इटली देशैः नेतृभिः हमास इस्राएल आक्रमणानाम् आलोचना विहिता। आक्रमणेषु अत्र मृतकानां संख्या 60,000 सञ्जाता अस्ति। वित्तमन्त्रिणा निर्मला सीतारमणः G20 इत्यस्य सम्मेलनस्य PMCBG इत्यनेन साकं विश्वबैङ्क अन्ताराष्ट्रिय मुद्राकोषस्य वार्षिकोपवेशने भागं ग्रहीतुं मोरक्को-देशं सम्प्राप्तवती। प्रधानमन्त्री नरेन्द्र मोदी एशियाई क्रीडासु समाविष्टक्रीडकैः सार्धं नवदिल्ल्यां सम्भाषणं विहितं, सम्बोधनम् अपि कृतम्। अयि संस्कृत सेवारताः प्रियाः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थितोऽहं ज्ञानविज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारमादाय। अस्माभिः साकं संवादाय उपस्थितोऽस्ति अस्माकं सहयोगिना युवराज भट्टराई वर्येण सह विशिष्टातिथिः। नमो नमः प्रिय श्रोतारः। अद्यतन संस्कृत साप्ताहिकीति कार्यक्रमे सम्भाषणार्थम् उपस्थितः विशिष्टः अतिथिरस्ति अनेक शास्त्र व्युत्पन्नः नैक संस्कृत संवर्धन कार्यक्रमाणां प्रवर्तकः, प्रखर प्रवक्ता, दिल्ली विश्वविद्यालयस्य संस्कृत विभागस्य सहाचार्यः प्रोफेसर श्रुतिकान्त पाण्डेय महोदयः। मान्यवर, भूयो भूयो नमो वाकं प्रशास्य संस्कृत साप्ताहिकी कार्यक्रमे स्वागतं व्याहरामि।
धन्यवादाः। नितरां प्रीतोऽस्मि। स्वस्ति भवते आकाशवाण्यै च। अस्तु आचार्यवर, आदौ तावत् अहं प्रष्टुमिच्छामि, भवान् खलु दिल्ली विश्वविद्यालये संस्कृतं पाठयति। अहं ज्ञातुमिच्छामि यत् साम्प्रतिकं शासनं भारतीयप्राचीनमूल्यानां रिक्थानां च संरक्षणे प्रतिबद्धं दृश्यते। परं संस्कृतशिक्षणसन्दर्भे अस्य शासनस्य दृष्टिः नीतिर्वा कीदृशी वर्तते? प्राध्यापकत्वेन भवता किम् अनुभूतं? कृपया प्रोच्यताम्, संस्कृतम् अवलम्ब्य। अस्तु बहुशोभनम्। अद्यतनीयं शासनं संस्कृतिं च प्रति अतीव अनुकूला प्रतीयते। अस्य भावः राष्ट्रिय शिक्षानीतौ योग आयुर्वेद सदृशानां विधानां प्रति शासनस्य प्रोत्साहने, भारतीय ज्ञान परंपरा, संस्कृत ज्ञान प्रणाली इत्यादिषु सर्वकारेण विधीयमानानां विशेष प्रयासानां माध्यमेन, सहैव च यत् अनेकानां केन्द्रीय संस्कृत विश्वविद्यालयानां स्थापनं शासनेन कृतमस्ति। भारतीय ज्ञान परंपराम् आधृत्य पुस्तकानां पुनर्प्रकाशनं, पाण्डुलिपीनाम् अन्वेषणं, तेषां संरक्षणं, प्रकाशनं च इत्यादिभिः नैकैः कार्यैः एवं सुस्थापितं भवति यत् साम्प्रतिकं शासनं संस्कृतं प्रति अतीव अनुकूलमस्ति। अस्तु, मन्ये संस्कृतमेव अस्माकं रिक्थम् अस्ति, तत्कृत्य पाण्डुलिपीनां स्यात् विश्वविद्यालयानाम् अपि संस्कृतविश्वविद्यालयानां स्थापना इति विषये अनुकूलत्वं भवद्भिः अत्र प्रतिपादितम्। अस्तु श्रुतिकान्त महोदय, अर्वाचीनसाहित्यिकाः जनाश्च प्रायः सर्वत्र काव्यसाहित्यस्य आधारभूतं तत्त्वं सत्यं शिवं सुन्दरम् इति उद्घोषयन्ति। अहं ज्ञातुमिच्छामि यत् किं प्राच्यसाहित्यग्रन्थेषु सत्यं शिवं सुन्दरम् इति शब्देन कुत्रापि उल्लेखो वर्तते वा? नास्ति चेत् कथम् आधुनिककाव्यमर्मज्ञाः साहित्ये एतस्य मूलाधारतां प्रतिपादयन्ति? कृपया प्रोच्यताम्। अस्तु बहुशोभनम्। सत्यं शिवं सुन्दरं चेति भारतीय सभ्यता संस्कृतेः च प्रतीकवाक्यमस्ति। अथर्ववेदे उद्घोषः प्राप्यते यत् सत्येनोत्तभिता भूमिः। यदेषा भूमिः इयं खलु संसारं सत्येनैव आधृतमस्ति। अस्यार्थः अस्ति यत् संसारे सत्यमेव जयते नानृतम्। यथा अस्माकं शासकीयं वाक्यमपि अस्ति, मुण्डकोपनिषदि एतत् वर्णितमस्ति। तो अस्य अर्थः अस्ति यत् अस्माकं संस्कृतिः सत्यमेव जीवनस्य आधारत्वेन स्वीकरोति। यच्च सत्यमस्ति तदेव अस्माभिः शिव कल्याणप्रद इति रूपेण अपि स्वीक्रियते। यच्च शिवमस्ति अर्थात् कल्याणकरम् अस्ति तदेव अस्माकं कृते सुन्दरं ग्राह्यं च अस्ति इति अस्माकं संस्कृतेः सन्देशः अस्ति। अस्तु, एतत् विभिन्नेषु ग्रन्थेषु प्राचीनकाले आधुनिककाले चापि विविधरूपैः वर्णितमस्ति। अद्यतनीया या अस्माकं संस्कृतिः वर्तते, यत्र उपभोगः, जीवनस्य आनन्दः अथवा अन्ये विषयाः प्राधान्येन स्वीक्रियन्ते, तो तस्मिन् सन्दर्भे सत्यं शिवं सुन्दरम् इति ध्येयवाक्यम् अस्मान् प्रेरयति, अस्मान् उच्च स्थाने, उच्च विचारेषु, उच्च व्यवहारेषु च प्रेरयति। अस्तु, अत्र भवद्भिः अस्य मूलाधारतम् अथर्ववेदात् प्रतिपादितम् इति अहं मन्ये। अस्तु, अन्यच्च महोदय, यदा भवता संस्कृतसाहित्यस्य अध्यापनम् आरब्धं, यतोहि सुदीर्घम् अस्ति भवताम् अध्यापनस्य अत्र कालः सुदीर्घः अस्ति, तदानीन्तन शैक्षिकसाहित्यिकवातावरणं साम्प्रतिकं साहित्यिकवातावरणं च कथं विद्यते? अस्तु बहुशोभनं। प्रायः 25 वर्षाणि पूर्वं यथा आर्थिकोदारीकरणं समारब्धं, तदा व्यावसायिकपाठ्यक्रमाणां प्राधान्यं, विद्यार्थिनां रुचिः अपि आजीविकोपार्जनं प्रति समेधिता। तेन संस्कृतसदृशानां विषयाणां प्रति सामान्यविद्यार्थिनां रुचिः अल्पतरा जाता। परं वर्तमानशासनेन नैकाः निर्णयाः विहिताः, येन स्थितिः भिन्ना सञ्जाता अस्ति। यथा अस्माभिः ज्ञातमेव यत् नूतनशिक्षानीतेः ये प्रावधानानि सन्ति, केन्द्रीय संस्कृत विश्वविद्यालयानां स्थापनया योग आयुर्वेद भारतीय ज्ञान परंपरा संस्कृत ज्ञान परंपरा इत्यादीनां संरक्षणेनापि स्थितिः परिवर्तिता अस्ति। आकाशवाणी दूरदर्शन आदि जनसंचार माध्यमेषु संस्कृत कार्यक्रमाः एधिताः सन्ति। एवं संस्कृत संस्थाभिः कृते अर्थसाहाय्यमपि एधितमस्ति सर्वकारस्य पक्षतः। तो एभिः कारणैः न केवलं विद्यार्थिनां रुचिः संस्कृतं प्रति वर्धिता अस्ति, अपितु
ये बुद्धिमत्तराः अथवा आजीविकोपार्जने आकाङ्क्षिणः विद्यार्थिनः सन्ति तेऽपि संस्कृतं प्रति अनुरक्ताः जायन्ते। अस्तु, भवतां कथनमस्ति योगेन अथवा संस्कृतेन आयुर्वेदेन यादृशम् अधुना प्रतिष्ठा प्राप्यते तेन जनाः अतोपि प्रेरिताः सन्ति शैक्षिकक्षेत्रे। अस्तु, अत्र योगस्य तु योगदिवसस्य स्थापना अपि जाता इति कृत्वा है न। अस्तु महोदय, आधुनिकयुगे संस्कृतलेखकानां संस्कृतमनीषिणां किमधिकं संस्कृतछात्राणामपि स्थितिः शोचनीया दृश्यते। प्रतीयते यत् सामाजिकपरिवर्तने तेषां कापि भूमिका नैव वर्तते। यद्यपि भवद्भिः तत्र प्रतिपादितं योगस्य आयुर्वेदस्य तु अत्र स्थितिः शोभना जाता, प्रतीयते यत् सामाजिकपरिवर्तने तेषां कापि भूमिका नैव वर्तते। अहं ज्ञातुमिहे यत् भारतीयसमाजे संस्कृतलेखकानां विशेषतः संस्कृतबुद्धिजीविनां मनीषिणां च प्रभावकरी भूमिका कथं वा भवितुं शक्नोति सामाजिकदृशा? अस्तु, मया ज्ञातं भवतः प्रश्नं। मया इण्टर्नेट् माध्यमेन ज्ञातमस्ति यत् 2013 वर्षे संस्कृतपत्रपत्रिकाणां संख्या प्रायः 70 मिता आसीत्। परं साम्प्रतं तेषां संख्या शताधिका जाता अस्ति। तो अस्य भावार्थः अस्ति यत् संस्कृतभाषायां जनाः अधिकं लिख्यमानाः सन्ति, पत्रपत्रिकाणां प्रसारः अपि वर्धितः अस्ति, तेन पठन्तः अपि स्युः, एवं पाठकाः अपि अधिकतराः सन्ति। साम्प्रतं च यत् शासनेन प्रलोभनम् अथवा पुरस्कारः प्रदीयते तस्य कारणेन संस्कृतभाषायां ग्रन्थलेखकानां, शोधकर्तॄणां, प्रकाशकानां च कृते प्रभूताः सम्भावनाः उद्भूताः सन्ति। विशेषतया विश्वविद्यालय अनुदान आयोग पक्षतः संस्कृतग्रन्थानां विविधभाषासु अनुवादार्थं प्रावधानं विहितमस्ति। अस्तु, अत्र भवन्तः कथयितुम् इच्छन्ति यत् लेखनेन आयुर्वेदपुस्तकानाम् अथवा पत्रपत्रिकाणां तेन समाजे प्रभावः भवति इति। एवमेव। अस्तु महोदय, अधुना यथा प्रविधीनां प्राचुर्येण जनाः शिक्षाक्षेत्रे अपि लाभान्विताः सन्ति, अतोपि AI इति कृत्रिमबुद्धिमत्ता सन्निभानां प्रविधीनां प्रयोगे उत्सुकाः सन्ति, तदा संस्कृतसमाजस्य कृते किमस्ति बृहत्तमं समाह्वानम्? अस्मिन् विषये किमस्ति भवतः अभिमतम्? न समाह्वानम्, अहं तु सम्भावनां पश्यामि। यतोहि सर्वे जानन्ति यत् संस्कृतभाषा सर्वप्राचीना सत्यपि नितरां वैज्ञानिकी प्राविधिकदृशा च समृद्धा अस्ति इति कृत्वा संगणकीयदृशा अपि एषा अतीव समीचीना अस्ति इति बहवो विद्वांसः कथयन्ति। कृत्रिमबुद्धिमत्तायाः प्रयोगेण वयं न केवलं व्याकरणम् अधीतुं शक्नुमः, अपि तु अनुवादकार्ये अपि सक्षमाः भवामः। साम्प्रतं लक्षशः संस्कृतग्रन्थाः सामाजिकमाध्यमेषु उपलब्धाः सन्ति। संस्कृतकक्षाणां, नाटकानां, काव्यपाठानां, मन्त्राणां, स्तोत्राणां च प्रस्तुतिः अत्र कर्तुं शक्यते। तत्र प्रस्तुतिकर्तारः अपि सन्ति, श्रोतारः च अपि सन्ति। मन्ये अत्र समाह्वानं नास्ति, अत्र तु सम्भावना अस्ति इति भवतां मतम् अस्ति, अभिमतम् अस्ति। अस्तु महोदय, वैयक्तिकं किमपि पृच्छामि एकम् अन्तिमं तावत्। पाण्डे महोदय, संस्कृतक्षेत्रे सर्वादौ भवान् कैः विद्वद्भिः साकं मिलितवान्? तदानीं संस्कृतक्षेत्रे के तादृशाः जनाः आसन् यैः भवान् भृशं प्रभावितः? अस्तु, सर्वप्रथमं तु आकाशवाण्यामेव अहं संस्कृतवार्ता एकांशे आसम्। तदा विजयश्री कौशिक महाभागां, ततश्च डॉक्टर बलदेवानंद सागर महोदयं मिलितवान्। एवं तो एतैः संस्कृतसम्बद्धैः विद्वद्भिः साकम् एकेन नूतनेन संसारेण मम परिचयः जातः। ततः विश्वविद्यालये अन्य संस्थासु चापि संस्कृतज्ञाः आसन्, ये अतीव प्रभावशालिनः आसन्। तो मुख्यतया आकाशवाण्यां तु सागर महाभागाः, विजयश्री कौशिक महाभागाः। अस्तु महोदय, भवता सम्भाषणार्थं नैजः बहुमूल्यः समयः कल्पितः, एतदर्थं भवते भूयांसो धन्यवादाः। अस्तु, भवते युवकवये आकाशवाणीदलाय श्रोतृजनेभ्यश्च सन्तु मे शिवकामाः। वर्धन्तां संस्कृतकार्यक्रमस्य श्रोतारः, अभिवर्धन्तां संस्कृतभाषाभाषिणो जनाः। नमो नमः। धन्यवादाः। अयि रसिकाः श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीया सहयोगिनी निधि झा। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति
कामयामहे। अग्निहोत्रस्य वायुप्रदूषणं जलप्रदूषणं तथा मानवस्वास्थ्यस्य उपरि सकारात्मकप्रभावः इति विषये जयपुरस्य गान्धीनगरस्य राजकीय महाराज आचार्य संस्कृतमहाविद्यालये व्याख्यानं सञ्जातम्। प्रतिभागिनः सूर्यास्तसमये प्रत्यक्षरूपेण अग्निहोत्रम् अकुर्वन्। अग्निहोत्रात् पूर्वं पश्चात् च तस्य तेजस्य मापनार्थं विशेषव्यवस्था कृता आसीत्। मुख्यातिथिः जर्मन एसोसिएशन ऑफ होम थेरेपी इत्यस्य अध्यक्षः डॉक्टर उल्रिच बर्ग इत्येषः अग्निहोत्रस्य वैज्ञानिक पर्यावरण प्रभावान् प्रशंसितवान्। उत्तराखण्ड वक्फ बोर्ड इत्यनेन राज्यस्य प्रथमा मदरसा स्थापिता यत् NCERT पाठ्यक्रमस्य अन्तर्गतं सामान्य शिक्षां प्रदास्यति, यत्र अरबी भाषामतिरिच्य ऐच्छिकविषयरूपेण संस्कृतमपि वर्तते। धन्यवादः। अयि संस्कृतसमाराधकाः प्रियबालाः, अधुना कार्यक्रमस्य अग्रे बालवल्लरी-प्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय च जतिन शर्मा किं प्रस्तौति आगच्छन्तु शृण्मः तावत्। अयि भो बालाः, अद्य वयं बुद्धिमान् शिष्यः इतीमां कथां शृण्मः। वाराणसी नगरे एकं गुरुकुलम् आसीत्। तत्रत्य गुरुः महापण्डितः आसीत्। विद्याभ्यासार्थं तस्य आश्रमे बहवः शिष्याः वसन्ति स्म। एकदा कश्चन तरुणः गोपालकः आश्रमम् आगतवान्। आश्रमे गोपालकं दृष्ट्वा शिष्याः आश्चर्यचकिताः अभवन्। ते चिन्तितवन्तः यत् आश्रमे गोपालकः किं करोति। गोपालकः गुरोः समीपं गतवान्। सः उक्तवान्, आचार्य, अहं विद्याभ्यासार्थम् आगतवान्। सर्वे शिष्याः तत् श्रुत्वा गोपालकस्य परिहासं कृतवन्तः, परन्तु गुरुः गोपालकं प्रीत्या दृष्टवान्। सः गोपालकस्य बुद्धिपरीक्षार्थं पृष्टवान् यत् वत्स, देवः कुत्र अस्ति? तदा गोपालकः उक्तवान्, आचार्य, देवः कुत्र नास्ति। कृपया भवानेव समाधानं वदतु। सन्तुष्टः गुरुः उक्तवान्, देवः सर्वत्र अस्ति। देवः सर्वव्यापी। भवान् बुद्धिमान्, अतः अत्रैव वसतु इति गुरुः उक्तवान्। अनेन अवगम्यते यत् रूपेण गुणस्य निर्धारणं न करणीयम्। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतमिति। अस्मिन् प्रभागे नानाविधवाक्यानि ऐक्यभावयुतासु भाषासु प्रस्तूयते अस्माकं सहयोगिनया मुदिता वेतालेन। प्रथमं वाक्यमस्ति भारतस्य दक्षिणभागे केरलमस्ति। पहला वाक्य है भारत के दक्षिण भाग में केरल राज्य है। सिंधी में भारत जे दक्षिण भाग में केरल राज्य आहे। द्वितीयं वाक्यमस्ति अस्य राजधानी तिरुवनंतपुरम अस्ति। दूसरा वाक्य है इसकी राजधानी तिरुवनंतपुरम है। सिंधी में हिणजी राजधानी तिरुवनंतपुरम आहे। तृतीयं वाक्यमस्ति अस्य पश्चिम भागे अरब सागरः अस्ति। तीसरा वाक्य है इसके पश्चिम भाग में अरब सागर स्थित है। सिंधी में हिणजी पश्चिम भाग में अरब सागर आहे। धन्यवादाः। अहो सम्यक्। प्रियाः श्रोतारः, आगता गमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मेलिष्यामः इति अस्ति मे वचनं। तावत्पर्यन्तं भवन्तः सर्वे स्वीयजिज्ञासां प्रतिपुष्टिप्रक्रियाम् अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकं ईमेल सङ्केतो वर्तते nhdsanskrit@gmail.com इति। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।